स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रीतिर्यजमानो मारुतः वृष्टिमाकरः शोभञ्जवानो वेदाते पूजगमाया अग्निज्योः मानवः शूरचक्षुषो विश्वेनो देवा आवसगमन्या वदनकर्णे शृणुयामदेवा वदनं पश्येम शाविराजया यस्तेरे रंगे षष्ठो वागं षष्ठानो वृभ्यासे वाहिरे वाहिकं जदायो शतावेनो शरदो अरन्ति देवा जगरानश्चगरा जरसं तन्नो नाम पुत्रासो यत्र पितरो भवन्ति मारो मदयारिकदा युर्गन्तो आदित्रिजो रादित्रिरन्तरिक्षमदित्रिमाता सापिता सापुत्रा विश्वे देवा आदित्रिः पञ्चजनम् आदित्रिजातमदित्रिजातवम् द्योः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे